श्रीनारायणकवचं श्रीगणेशाय नमः। राजोवाच यया गुप्तः सहस्राक्षः सवाहान् रिपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रिलोक्या बुभुजे श्रियं। भगवंस्तन्ममाख्याहि वर्मनारायणात्मकं यथा ततायिनः शत्रून् येन गुप्तो जयन्मृधे। श्रीशुक उवाच मृतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छते नारायणाख्यं वरमाह तदिहैकमनाः शृणु। श्रीविश्वरूप उवाच धौताङ्घ्रिपाणिराचम्य सपवित्र उदङ्मुखः कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः। नारायणमयं वर्म सन्नहेद्भय आगते दैवभूतात्मकर्मभ्यो नारायणमयः पुमान्। पादयोर्जानुनोरुर्वो रुदरे हृद्यथोरसि मुखे शिरस्यानुपूर्व्या दोङ्कारादीनि विन्यसेत्। ॐ नमो नारायणायेति विपर्ययमथापि वा करन्यासं ततः कुर्याद् द्वादशाक्षरविद्यया। प्रणवादियकारान्त मङ्गुल्यङ्गुष्ठपर्वसु न्यसेद्धृदय ओङ्कारं विकारमनुमूर्धनि। सकारं तु भ्रुवोर्मध्ये णकारं शिखया न्यसेत्। वेकारं नेत्रयोर्युञ्जान् नकारं सर्वसन्धिषु। मकारमस्त्रुमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः। सर्विसर्गं फणन्तं तत् सर्वदिक्षु विनिर्दिशेत्। ॐ विष्णवे नमः इत्यात्मानं परं ध्येयेत्। ध्येयं षट्शक्तिभिर्युतं विद्यातेजस्तपोमूर्तिमिमं मन्त्रमुदाहरेत्। ॐ हरिर्विदध्यान् मम सर्वरक्षां न्यस्ताङ्घ्रिपद्मः पदगेन्द्रपृष्ठे। दरारिचर्मासि गदेषु चाप पाशान् दधानोऽष्टगुणोऽष्टबाहुः। जलेषु मां रक्षतु मत्स्यमूर्तिर्यादो गणेभ्यो वरुणस्य पाशात्। स्थलेषु माया बटुवामनोऽव्यात् त्रिविक्रमः खेवतु विश्वरूपः। दुर्गे स्वटव्याजिमुखादिषु प्रभुः पाया नृसिंहोऽसुरयूथपारिः। विमुञ्चतो यस्य महाट्टहासं दिशो विनिर्दुन्यपतश्च गर्भाः। रक्षत्वसौ माध्वनियज्ञकल्पः स्वदष्टयोनीतधरो वराहः। रामोद्रिकूटे स्वथ विप्रवासे सलक्ष्मणो व्याध्वर्ताग्रजो मामुग्रधर्मादखिलात् प्रमादान्। नारायणः पातु नरश्च हासात्। दत्तस्त्वयोगादथ योगनाथः पायाद्गुणेशः कपिलः कर्मबन्धात्। सनत्कुमारोऽवतु कामदेवा द्वयग्रीवो मां पथि देवहेलनात्। देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मां निरयादशेषात्। धनवन्तरिर्भगवान् पात्वपथ्यात् द्वन्द्वाद्भयाद्रिषभो निर्जितात्मा। यज्ञश्च लोकादवताज्जनान्ताद् बलो गणात् क्रोधवशादहीन्द्रः। द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाषण्डगणात् प्रमादात्। कल्किः कलेह कालमलात् प्रपातु धर्मावनायोरुग्रितावतारः। मां केशवो गदया प्रातरव्यात् गोविन्द आशङ्गव आत्तवेणुः। नारायणः प्राह्न उदात्तशक्तिर्मध्यन्दिने विष्णुररीन्द्रपाणिः। देवोपराह्ने मधुहोग्रधन्वा सायं त्रिधामावतु माधवो माम्। दोषे हृषीकेश उतार्धरात्रे निशीथ एकोऽवतु पद्मनाभः। श्रीवत्सधामा पररात्र ईशः
प्रत्युष ईशोऽसिधरो जनार्दनः दामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तानलतिग्मनेमि भ्रमत्समन्ताद्भगवत्प्रयुक्तं दन्दग्धिदन्दग्ध्यरिसैन्यमासु कक्षं यथा वातसखो हुतासः गदेशनिस्पर्शनविस्फुलिङ्गे निस्पिन्ध्यजितप्रियासि कूष्माण्डवैनायकयक्षरक्षो भूतग्रहाश्चूर्णयचूर्णयारीन् त्वं यातु धानप्रमथप्रेतमात्री पिशाचविप्रग्रहघोरदृष्टीन् नरेन्द्रविद्रावय कृष्णपूरितो भीमस्वनोरेर्हृदयानि कम्पयन् त्वं तिग्मधारासि वरारिसैन्यमीशप्रयुक्तो मम छिन्धि छिन्धि चक्षुंसि चर्मन् शतचन्द्रछादय द्विषामघानां हरपापचक्षुषां यन्नो भयं ग्रहेभ्यो भूत् केतुभ्यो नृभ्य एव च सरीसृपेभ्यो दंष्ट्रिभ्य भूतेभ्यो घेभ्य एव च शर्माण्येतानि भगवन्नाम रूपास्त्रकीर्तनात् प्रयान्तु सञ्चयं सद्यो येन्ये श्रेयः प्रतीपकाः गरुणो भगवांस्तोत्रस्तोमश्छन्दोमयः प्रभुः रक्षत्वशेषकृच्छ्रेभ्यो विश्वक्षेणः स्वनामभिः सर्वापद्यो हरेर्नाम रूपयानायुधानिनः बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः यथा हि भगवानेव वस्तुतः सदसच्चयत् सत्येनानेन नः सर्वे यान्तु नाशमुपद्रवाः यथैकाज्ञानुभावानां विकल्परहितः स्वयं भूषणायुधलिङ्गाख्या धत्ते शक्तिः स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः विदिक्षुदिक्षूर्ध्वमदः समन्ता दन्तर्बहिर्भगवान्नारसिंहः प्रहापयन् लोकभयं स्वनेन स्वतेजसा ग्रस्तसमस्ततेजाः मघवन्निदमाख्यातं वर्मनारायणात्मकं विजेष्यञ्जसा येन दंसितोऽसुरयूथपान् एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा पदा वा संस्पृशेत् सद्यः साध्वसात् स विमुच्यते न कुतश्चिद्भयं तस्य विद्यां धारयतो भवेत् राजदस्योग्रहादिभ्यो व्याध्यादिभ्यश्च कहिर्चित् इमां विद्यां पुरा कश्चित् कौशिको धारयन् द्विजः योगधारणया स्वाङ्गं जहौषा मरुधन्वनी तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्ररथस्त्रीभिर्वृतो यत्र दुजक्षयः गगनान्यपतत् सद्यः स विमानो ह्यवाक्शिराः स बालखिल्यवचना दस्थिन्यादाय विस्मितः प्रास्य प्राची सरस्वत्यां स्नात्वा धाम स्वमन्वगात् य इदं शृणुयात् काले यो धारयति चादृतः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् श्रीशुक उवाच एतां विद्यामधिगतो विश्वरूपाच्छक्रतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृगेसुरान्। श्रीमद्भागवते महापुराणे षष्ठस्कन्धे अष्टमेऽध्याये नारायणवर्मस्तोत्रं सम्पूर्णम्। श्रीगणेशाय नमः। राजोवाच यया गुप्तः सहस्राक्षः सवाहान् रिपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रिलोक्या बुभुजे श्रियं भगवंस्तन्ममाख्याहि वर्मनारायणात्मकं यथा ततायिनः शत्रून् येन गुप्तो जयन्मृधे। श्रीशुक उवाच मृतः पुरोहितस्त्वाष्ट्रो
महेन्द्रायानुपृच्छते। नारायणाख्यं वरमाह तदिहैकमनाः शृणु। श्रीविश्वरूप उवाच धौताङ्घ्रिपाणिराचम्य स पवित्र उदङ्मुखः कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः। नारायणमयं वर्म सन्नहेद्भय आगते दैवभूतात्मकर्मभ्यो नारायणमयः पुमान्। पादयोर्जानुनोरुर्वो रुदरे हृद्यथोरसि मुखे शिरस्यानुपूर्व्या दोङ्कारादीनि विन्यसेत्। ॐ नमो नारायणायेति विपर्ययमथापि वा करन्यासं ततः कुर्याद् द्वादशाक्षरविद्यया। प्रणवादियकारान्त मङ्गुल्यङ्गुष्ठपर्वसु न्यसेद्धृदय ओङ्कारं विकारमनुमूर्धनि। सकारं तु भ्रुवोर्मध्ये णकारं शिखया न्यसेत्। वेकारं नेत्रयोर्युञ्जान् नकारं सर्वसन्धिषु। मकारमस्त्रुमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः। सर्विसर्गं फणन्तं तत् सर्वदिक्षु विनिर्दिशेत्। ॐ विष्णवे नमः इत्यात्मानं परं ध्येयेत्। ध्येयं षट्शक्तिभिर्युतं विद्यातेजस्तपोमूर्तिमिमं मन्त्रमुदाहरेत्। ॐ हरिर्विदध्यान् मम सर्वरक्षां न्यस्ताङ्घ्रिपद्मः पदगेन्द्रपृष्ठे। दरारिचर्मासि गदेषु चाप पाशान् दधानोऽष्टगुणोऽष्टबाहुः। जलेषु मां रक्षतु मत्स्यमूर्तिर्यादो गणेभ्यो वरुणस्य पाशात्। स्थलेषु माया बटुवामनोऽव्यात् त्रिविक्रमः खेवतु विश्वरूपः। दुर्गे स्वटव्याजिमुखादिषु प्रभुः पाया नृसिंहोऽसुरयूथपारिः। विमुञ्चतो यस्य महाट्टहासं दिशो विनिर्दुन्यपतश्च गर्भाः। रक्षत्वसौ माध्वनियज्ञकल्पः स्वदष्टयोनीतधरो वराहः। रामोद्रिकूटे स्वथ विप्रवासे स लक्ष्मणो व्याध्वर्ताग्रजो मामुग्रधर्मादखिलात् प्रमादान्। नारायणः पातु नरश्च हासात्। दत्तस्त्वयोगादथ योगनाथः पायाद्गुणेशः कपिलः कर्मबन्धात्। सनत्कुमारोऽवतु कामदेवा द्वयग्रीवो मां पथि देवहेलनात्। देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मां निरयादशेषात्। धनवन्तरिर्भगवान् पात्वपथ्यात् द्वन्द्वाद्भयाद्रिषभो निर्जितात्मा। यज्ञश्च लोकादवताज्जनान्ताद् बलो गणात् क्रोधवशादहीन्द्रः। द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाषण्डगणात् प्रमादात्। कल्किः कलेहकालमलात् प्रपातु धर्मावनायोरुग्रितावतारः। मां केशवो गदया प्रातरव्यात् गोविन्द आशङ्गव आत्तवेणुः। नारायणः प्राह्न उदात्तशक्तिर्मध्यन्दिने विष्णुररीन्द्रपाणिः। देवोपराह्ने मधुहोग्रधन्वा सायं त्रिधामावतु माधवो माम्। दोषे हृषीकेश उतार्धरात्रे निशीथ एकोऽवतु पद्मनाभः। श्रीवत्सधामा पररात्र ईशः प्रत्यूष ईशोऽसिधरो जनार्दनः। दामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः। चक्रं युगान्तानलतिग्मनेमि भ्रमत्समन्ताद्भगवत्प्रयुक्तं। दन्दग्धिदन्दग्ध्यरिसैन्यमासु कक्षं यथा वातसखो हुताशः। गदेशनिस्पर्शनविस्फुलिङ्गे निस्पिन्धि निस्पिन्ध्यजितप्रियासि। कूष्माण्डवैनायकयक्षरक्षो
भूतग्रहाश्चूर्णय चूर्णयारीन् त्वं यातु धानप्रमथः प्रेतमात्री पिशाचविप्रग्रहघोरदृष्टीन् नरेन्द्रविद्रावय कृष्णपूरितो भीमस्वनोरेर्हृदयानि कम्पयन् त्वं तिग्मधारासि वरारिसैन्यमीशप्रयुक्तो मम छिन्धि छिन्धि चक्षुंसि चर्मन् शतचन्द्रछादय द्विषामघानां हरपापचक्षुषां यन्नो भयं गृहेभ्यो भूत् केतुभ्यो नृभ्य एव च सरीसृपेभ्यो दंष्ट्रिभ्यः भूतेभ्यो घेभ्य एव च शर्माण्डेतानि भगवन्नाम रूपास्त्रकीर्तनात् प्रयान्तु संचयं सद्यो येन्ये श्रेयः प्रतीपकाः गरुणो भगवांस्तोत्रस्तोमश्छन्दोमयः प्रभुः रक्षत्वशेषकृच्छ्रेभ्यो विश्वक्षेणः स्वनामभिः सर्वापद्यो हरेर्नाम रूपयानायुधानिनः बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः यथा हि भगवानेव वस्तुतः सदसच्चयत् सत्येनानेन नः सर्वे यान्तु नाशमुपद्रवाः यथैकाज्ञानुभावानां विकल्परहितः स्वयं भूषणायुधलिङ्गाख्या दत्ते शक्तिः स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः विदिक्षुदिक्षूर्ध्वमदः समन्ता दन्तर्बहिर्भगवान्नारसिंहः प्रहापयन् लोकभयं स्वनेन स्वतेजसा ग्रस्तसमस्ततेजाः मघवन्निदमाख्यातं वर्मनारायणात्मकं विजेष्यञ्जसा येन दंसितोऽसुरयूथपान् एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा पदा वा संस्पृशेत् सद्यः साध्वसात् स विमुच्यते न कुतश्चिद्भयं तस्य विद्यां धारयतो भवेत् राजदस्योग्रहादिभ्यो व्याध्यादिभ्यश्च कहिर्चित् इमां विद्यां पुरा कश्चित् कौशिको धारयन् द्विजः योगधारणया स्वाङ्गं जहौषा मरुधन्वनी तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्ररथस्त्रीभिर्वृतो यत्र दुजक्षयः गगनान्यपतत् सद्यः स विमानो ह्यवाक्शिराः स बालखिल्यवचना दस्थिन्यादाय विस्मितः प्रास्य प्राची सरस्वत्यां स्नात्वा धाम स्वमन्वगात् य इदं शृणुयात् काले यो धारयति चादृतः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् श्रीशुक उवाच एतां विद्यामधिगतो विश्वरूपाच्छक्रतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृगेसुरान्। श्रीमद्भागवते महापुराणे षष्ठस्कन्धे अष्टमेऽध्याये नारायणवर्मस्तोत्रं सम्पूर्णम्। श्रीगणेशाय नमः। राजोवाच यया गुप्तः सहस्राक्षः सवाहान् रिपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रिलोक्या बुभुजे श्रियं भगवंस्तन्ममाख्याहि वर्मनारायणात्मकं यथा ततायिनः शत्रून् येन गुप्तो जयन्मृधे। श्रीशुक उवाच मृतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छते नारायणाख्यं वरमाह तदिहैकमनाः शृणु। श्रीविश्वरूप उवाच धौताङ्घ्रिपाणिराचम्य सपवित्र उदङ्मुखः कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः नारायणमयं वर्म सन्नहेद्भय आगते दैवभूतात्मकर्मभ्यो नारायणमयः पुमान् पादयोर्जानुनोरुर्वो
रुदरे हृद्यथोरसि मुखे शिरस्यानुपूर्व्या दोङ्कारादीनि विन्यसेत्। ॐ नमो नारायणायेति विपर्ययमथापि वा करन्यासं ततः कुर्यात् द्वादशाक्षरविद्यया प्रणवादियकारान्त मङ्गुल्यङ्गुष्ठपर्वसु न्यसेद्धृदय ओङ्कारं विकारमनुमूर्धनि सकारं तु भ्रुवोर्मध्ये णकारं शिखया न्यसेत् वेकारं नेत्रयोर्युञ्जान् नकारं सर्वसन्धिषु मकारमस्त्रुमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः सर्विसर्गं फणन्तं तत् सर्वदिक्षु विनिर्दिशेत्। ॐ विष्णवे नमः इत्यात्मानं परं ध्येयेत् ध्येयं षट्शक्तिभिर्युतं विद्यातेजस्तपोमूर्तिमिमं मन्त्रमुदाहरेत्। ॐ हरिर्विदध्यान् मम सर्वरक्षां न्यस्ताङ्घ्रिपद्मः पदगेन्द्रपृष्ठे दरारिचर्मासि गदेषु चाप पाशान् दधानोऽष्टगुणोऽष्टबाहुः जलेषु मां रक्षतु मत्स्यमूर्तिर्यादो गणेभ्यो वरुणस्य पाशात् स्थलेषु माया भटुवामनोऽव्यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गे स्वटव्याजिमुखादिषु प्रभुः पाया नृसिंहोऽसुरयूथपारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनिर्दुन्यपतश्च गर्भाः रक्षत्वसौ माध्वनियज्ञकल्पः स्वदष्टयोनीतधरो वराहः रामोद्रिकूटे स्वथ विप्रवासे स लक्ष्मणो व्याध्वर्ताग्रजो मामुग्रधर्मादखिलात् प्रमादान् नारायणः पातु नरश्च हासात्। दत्तस्त्वयोगादथ योगनाथः पायाद्गुणेशः कपिलः कर्मबन्धात् सनत्कुमारो वतु कामदेवा द्वयग्रीवो मां पथि देवहेलनात् देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मां निरयादशेषात् धनवन्तरिर्भगवान् पात्वपथ्यात् द्वन्द्वाद्भयाद्रिषभो निर्जितात्मा यज्ञश्च लोकादवताज्जनान्ताद् बलो गणात् क्रोधवसादहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाषण्डगणात् प्रमादात् कल्किः कलेहकालमलात् प्रपातु धर्मावनायोरुग्रितावतारः मां केशवो गदया प्रातरव्यात् गोविन्द आशङ्गव आत्तवेणुः नारायणः प्राह्न उदात्तशक्तिर्मध्यन्दिने विष्णुररीन्द्रपाणिः देवोपराह्ने मधुहोग्रधन्वा सायं त्रिधामावतु माधवो मां दोषे हृषीकेश उतार्धरात्रे निशीथ एकोऽवतु पद्मनाभः श्रीवत्सधामा पररात्र ईशः प्रत्यूष ईशोऽसिधरो जनार्दनः दामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तानलतिग्मनेमि भ्रमत्समन्ताद्भगवत्प्रयुक्तं दन्दग्धिदन्दग्ध्यरिसैन्यमासु कक्षं यथा वातसखो हुतासः गदेशनिस्पर्शनविस्फुलिङ्गे निस्पिन्धि निस्पिन्ध्यजितप्रियासि कूष्माण्डवैनायकयक्षरक्षो भूतग्रहाश्चूर्णय चूर्णयारीन् त्वं यातु धानप्रमथप्रेतमात्री पिशाच विप्रग्रहघोरद्रष्टीन् नरेन्द्रविद्रावय कृष्णपूरितो भीमस्वनोरेर्हृदयानि कम्पयन् त्वं तिग्मधारासि वरारिसैन्यमीशप्रयुक्तो मम छिन्धि छिन्धि चक्षुंसि चर्मन् शतचन्द्रछादय द्विषामघानां हरपापचक्षुषां यन्नो भयं गृहेभ्यो भूत् केतुभ्यो नृभ्य एव च
सरीसृपेभ्यो दंष्ट्रिभ्यः भूतेभ्यो घेभ्य एव च शर्माण्येतानि भगवन्नाम रूपास्त्रकीर्तनात् प्रयान्तु संचयं सद्यो येन्ये श्रेयः प्रतीपकाः गरुणो भगवांस्तोत्रस्तोमश्छन्दोमयः प्रभुः रक्षत्वशेषकृच्छ्रेभ्यो विश्वक्षेणः स्वनामभिः सर्वापद्यो हरिर्नाम रूपयानायुधानिनः बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः यथा हि भगवानेव वस्तुतः सदसच्चयत् सत्येनानेन नः सर्वे यान्तु नाशमुपद्रवाः यथैकाज्ञानुभावानां विकल्परहितः स्वयं भूषणायुधलिङ्गाख्या दत्ते शक्तिः स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः विदिक्षुदिक्षूर्ध्वमदः समन्ता दन्तर्बहिर्भगवान्नारसिंहः प्रहापयन् लोकभयं स्वनेन स्वतेजसा ग्रस्तसमस्ततेजाः मघवन्निदमाख्यातं वर्मनारायणात्मकं विजेष्यञ्जसा येन दंसितोऽसुरयूथपान् एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा पदा वा संस्पृशेत् सद्यः साध्वसात् स विमुच्यते न कुतश्चिद्भयं तस्य विद्यां धारयतो भवेत् राजदस्योग्रहादिभ्यो व्याध्यादिभ्यश्च कहिर्चित् इमां विद्यां पुरा कश्चित् कौशिको धारयन् द्विजः योगधारणया स्वाङ्गं जहौषा मरुधन्वनी तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्ररथस्त्रीभिर्वृतो यत्र दुजक्षयः गगनान्यपतत् सद्यः स विमानो ह्यवाक्शिराः स बालखिल्यवचना दस्थिन्यादाय विस्मितः प्रास्य प्राची सरस्वत्यां स्नात्वा धाम स्वमन्वगात् य इदं शृणुयात् काले यो धारयति चादृतः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् श्रीशुक उवाच एतां विद्यामधिगतो विश्वरूपाच्छक्रतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृगेसुरान्। श्रीमद्भागवते महापुराणे षष्ठस्कन्धे अष्टमेऽध्याये नारायणवर्मस्तोत्रं सम्पूर्णम्। श्रीगणेशाय नमः। राजोवाच यया गुप्तः सहस्राक्षः सवाहान् रिपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रिलोक्या बुभुजे श्रियं भगवस्तन्ममाख्याहि वर्मनारायणात्मकं यथा ततायिनः शत्रून् येन गुप्तो जयन्मृधे। श्रीशुक उवाच मृतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छते नारायणाख्यं वरमाः तदिहैकमनाः शृणु। श्रीविश्वरूप उवाच धौताङ्घ्रिपाणिराचम्य सपवित्र उदङ्मुखः कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः नारायणमयं वर्म सन्नहेद्भय आगते दैवभूतात्मकर्मभ्यो नारायणमयः पुमान् पादयोर्जानुनोरुर्वो रुदरे हृद्यथोरसि मुखे शिरस्यानुपूर्व्या दोङ्कारादीनि विन्यसेत्। ॐ नमो नारायणायेति विपर्ययमथापि वा करन्यासं ततः कुर्याद् द्वादशाक्षरविद्यया प्रणवादियकारान्त मङ्गुल्यङ्गुष्ठपर्वसु न्यसेद्धृदय ओङ्कारं विकारमनुमूर्धनि सकारं तु भ्रुवोर्मध्ये णकारं शिखया न्यसेत् वेकारं नेत्रयोर्युञ्जान्
नकारं सर्वसन्धिषु मकारमस्त्रुमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः सर्विसर्गं फणन्तं तत् सर्वदिक्षु विनिर्दिशेत्। ॐ विष्णवे नमः इत्यात्मानं परं ध्येयेत् ध्येयं षट्शक्तिभिर्युतं विद्यातेजस्तपोमूर्तिमिमं मन्त्रमुदाहरेत्। ॐ हरिर्विदध्यान् मम सर्वरक्षां न्यस्ताङ्घ्रिपद्मः पदगेन्द्रपृष्ठे दरारिचर्मासि गदेषु चाप पाशान् दधानोऽष्टगुणोऽष्टबाहुः जलेषु मां रक्षतु मत्स्यमूर्तिर्यादो गणेभ्यो वरुणस्य पाशात् स्थलेषु माया भटुवामनोऽव्यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गे स्वटव्याजिमुखादिषु प्रभुः पाया नृसिंहोऽसुरयूथपारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनिर्दुन्यपतश्च गर्भाः रक्षत्वसौ माध्वनियज्ञकल्पः स्वदष्टयोनीतधरो वराहः रामोद्रिकूटे स्वथ विप्रवासे स लक्ष्मणो व्याध्वर्ताग्रजो मामुग्रधर्मादखिलात् प्रमादान् नारायणः पातु नरश्च हासात्। दत्तस्त्वयोगादथ योगनाथः पायाद्गुणेशः कपिलः कर्मबन्धात् सनत्कुमारो वतु कामदेवा द्वयग्रीवो मां पथि देवहेलनात् देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मां निरयादशेषात् धनवन्तरिर्भगवान् पात्वपथ्यात् द्वन्द्वाद्भयाद्रिषभो निर्जितात्मा यज्ञश्च लोकादवताज्जनान्ताद् बलो गणात् क्रोधवसादहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाषण्डगणात् प्रमादात् कल्किः कलेहकालमलात् प्रपातु धर्मावनायोरुग्रितावतारः मां केशवो गदया प्रातरव्यात् गोविन्द आशङ्गव आत्तवेणुः नारायणः प्राह्न उदात्तशक्तिर्मध्यन्दिने विष्णुररीन्द्रपाणिः देवोपराह्ने मधुहोग्रधन्वा सायं त्रिधामावतु माधवो मां दोषे हृषीकेश उतार्धरात्रे निशीथ एकोऽवतु पद्मनाभः श्रीवत्सधामा पररात्र ईशः प्रत्यूष ईशोऽसिधरो जनार्दनः दामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तानलतिग्मनेमि भ्रमत्समन्ताद्भगवत्प्रयुक्तं दन्दग्धिदन्दग्ध्यरिसैन्यमासु कक्षं यथा वातसखो हुतासः गदेशनिस्पर्शनविस्फुलिङ्गे निस्पिन्धि निस्पिन्ध्यजितप्रियासि कूष्माण्डवैनायकयक्षरक्षो भूतग्रहाश्चूर्णय चूर्णयारीन् त्वं यातु धानप्रमथप्रेतमात्री पिशाचविप्रग्रहघोरद्रष्टीन् नरेन्द्रविद्रावय कृष्णपूरितो भीमस्वनोरेर्हृदयानि कम्पयन् त्वं तिग्मधारासि वरारिसैन्यमीशप्रयुक्तो मम छिन्धि छिन्धि चक्षुंसि चर्मन् शतचन्द्रछादय द्विषामघानां हरपापचक्षुषां यन्नो भयं गृहेभ्यो भूत् केतुभ्यो नृभ्य एव च सरीसृपेभ्यो दंष्ट्रिभ्य भूतेभ्यो घेभ्य एव च शर्माण्डेतानि भगवन्नाम रूपास्त्रकीर्तनात् प्रयान्तु संशयं सद्यो येन्ये श्रेयः प्रतीपकाः गरुणो भगवांस्तोत्रस्तोमश्छन्दोमयः प्रभुः रक्षत्वशेषकृच्छ्रेभ्यो विश्वक्षेणः स्वनामभिः सर्वापद्यो हरिर्नाम रूपयानायुधानिनः बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः
यथा हि भगवानेव वस्तुतः सदसच्चयत् सत्येनानेन नः सर्वे यान्तु नाशमुपद्रवाः यथैकाज्ञानुभावानां विकल्परहितः स्वयं भूषणायुधलिङ्गाख्या दत्ते शक्तिः स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः विदिक्षुदिक्षूर्ध्वमदः समन्ता दन्तर्बहिर्भगवान्नारसिंहः प्रहापयन् लोकभयं स्वनेन स्वतेजसा ग्रस्तसमस्ततेजाः मघवन्निदमाख्यातं वर्मनारायणात्मकं विजेष्यञ्जसा येन दंसितोऽसुरयूथपान् एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा पदा वा संस्पृशेत् सद्यः साध्वसात् स विमुच्यते न कुतश्चिद्भयं तस्य विद्यां धारयतो भवेत् राजदस्योग्रहादिभ्यो व्याध्यादिभ्यश्च कहिर्चित् इमां विद्यां पुरा कश्चित् कौशिको धारयन् द्विजः योगधारणया स्वाङ्गं जहौषा मरुधन्वनी तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्ररथस्त्रीभिर्वृतो यत्र दुजक्षयः गगनान्यपतत् सद्यः स विमानो ह्यवाक्शिराः स बालखिल्यवचना दस्थिन्यादाय विस्मितः प्रास्य प्राची सरस्वत्यां स्नात्वा धाम स्वमन्वगात् य इदं शृणुयात् काले यो धारयति चादृतः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् श्रीशुक उवाच एतां विद्यामधिगतो विश्वरूपाच्छक्रतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृगेसुरान्। श्रीमद्भागवते महापुराणे षष्ठस्कन्धे अष्टमेऽध्याये नारायणवर्मस्तोत्रं सम्पूर्णम्। श्रीगणेशाय नमः। राजोवाच यया गुप्तः सहस्राक्षः सवाहान् रिपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रिलोक्या बुभुजे श्रियं भगवस्तन्ममाख्याहि वर्मनारायणात्मकं यथा ततायिनः शत्रून् येन गुप्तो जयन्मृधे। श्रीशुक उवाच मृतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छते नारायणाख्यं वरमाः तदिहैकमनाः शृणु। श्रीविश्वरूप उवाच धौताङ्घ्रिपाणिराचम्य सपवित्र उदङ्मुखः कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः नारायणमयं वर्म सन्नहेद्भय आगते दैवभूतात्मकर्मभ्यो नारायणमयः पुमान् पादयोर्जानुनोरुर्वो रुदरे हृद्यथोरसि मुखे शिरस्यानुपूर्व्या दोङ्कारादीनि विन्यसेत्। ॐ नमो नारायणायेति विपर्ययमथापि वा करन्यासं ततः कुर्याद् द्वादशाक्षरविद्यया प्रणवादियकारान्त मङ्गुल्यङ्गुष्ठपर्वसु न्यसेद्धृदय ओङ्कारं विकारमनुमूर्धनि सकारं तु भ्रुवोर्मध्ये णकारं शिखया न्यसेत् वेकारं नेत्रयोर्युञ्जान् नकारं सर्वसन्धिषु मकारमस्त्रुमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः सर्विसर्गं फणन्तं तत् सर्वदिक्षु विनिर्दिशेत्। ॐ विष्णवे नमः इत्यात्मानं परं ध्येयेत् ध्येयं षट्शक्तिभिर्युतं विद्यातेजस्तपोमूर्तिमिमं मन्त्रमुदाहरेत्। ॐ हरिर्विदध्यान् मम सर्वरक्षां न्यस्ताङ्घ्रिपद्मः पदगेन्द्रपृष्ठे
दरारिचर्मासि गदेषु चाप पाशान् दधानोऽष्टगुणोऽष्टबाहुः जलेषु मां रक्षतु मत्स्यमूर्तिर्यादो गणेभ्यो वरुणस्य पाशात् स्थलेषु माया भटुवामनोऽव्यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गे स्वटव्याजिमुखादिषु प्रभुः पाया नृसिंहोऽसुरयूथपारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनिर्दुन्यपतश्च गर्भाः रक्षत्वसौ माध्वनियज्ञकल्पः स्वदष्टयोनीतधरो वराहः रामोद्रिकूटे स्वथ विप्रवासे स लक्ष्मणो व्याध्वर्ताग्रजो मामुग्रधर्मादखिलात् प्रमादान् नारायणः पातु नरश्च हासात् दत्तस्त्वयोगादथ योगनाथः पायाद्गुणेशः कपिलः कर्मबन्धात् सनत्कुमारो वतु कामदेवा द्वयग्रीवो मां पथि देवहेलनात् देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मां निरयादशेषात् धनवन्तरिर्भगवान् पात्वपथ्यात् द्वन्द्वाद्भयाद्रिषभो निर्जितात्मा यज्ञश्च लोकादवताज्जनान्ताद् बलो गणात् क्रोधवसादहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाषण्डगणात् प्रमादात् कल्किः कलेहकालमलात् प्रपातु धर्मावनायोरुग्रितावतारः मां केशवो गदया प्रातरव्यात् गोविन्द आशङ्गव आत्तवेणुः नारायणः प्राह्न उदात्तशक्तिर्मध्यं दिने विष्णुररीन्द्रपाणिः देवोपराह्ने मधुहोग्रधन्वा सायं त्रिधामावतु माधवो मां दोषे हृषीकेश उतार्धरात्रे निशीथ एको वतु पद्मनाभः श्रीवत्सधामा पररात्र ईशः प्रत्यूष ईशोऽसिधरो जनार्दनः दामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तानलतिग्मनेमि भ्रमत्समन्ताद्भगवत्प्रयुक्तं दन्दग्धिदन्दग्ध्यरिसैन्यमासु कक्षं यथा वातसखो हुतासः गदेशनिस्पर्शनविस्फुलिङ्गे निस्पिन्धि निस्पिन्ध्यजितप्रियासि कूष्माण्डवैनायकयक्षरक्षो भूतग्रहाश्चूर्णय चूर्णयारीन् त्वं यातु धानप्रमथप्रेतमात्री पिशाचविप्रग्रहघोरद्रष्टीन् नरेन्द्रविद्रावय कृष्णपूरितो भीमस्वनोरेर्हृदयानि कम्पयन् त्वं तिग्मधारासि वरारिसैन्य मीशप्रयुक्तो मम छिन्धि छिन्धि चक्षुंसि चर्मन् शतचन्द्रछादय द्विषामघानां हरपापचक्षुषां यन्नो भयं गृहेभ्यो भूत् केतुभ्यो नृभ्य एव च सरीसृपेभ्यो दंष्ट्रिभ्य भूतेभ्यो घेभ्य एव च शर्माण्डेतानि भगवन्नाम रूपास्त्रकीर्तनात् प्रयान्तु संशयं सद्यो येन्ये श्रेयः प्रतीपकाः गरुणो भगवांस्तोत्रस्तोमश्छन्दोमयः प्रभुः रक्षत्वशेषकृच्छ्रेभ्यो विश्वक्षेणः स्वनामभिः सर्वापद्यो हरिर्नाम रूपयानायुधानिनः बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः यथा हि भगवानेव वस्तुतः सदसच्चयत् सत्येनानेन नः सर्वे यान्तु नाशमुपद्रवाः यथैकाज्ञानुभावानां विकल्परहितः स्वयं भूषणायुधलिङ्गाख्या दत्ते शक्तिः स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः विदिक्षुदिक्षूर्ध्वमदः समन्ता दन्तर्बहिर्भगवान्नारसिंहः
प्रहापयन् लोकभयं स्वनेन स्वतेजसा ग्रस्तसमस्ततेजाः मघवन्निदमाख्यातं वर्मनारायणात्मकं विजेष्यञ्जसा येन दंसितोऽसुरयूथपान् एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा पदा वा संस्पृशेत् सद्यः साध्वसात् स विमुच्यते न कुतश्चिद्भयं तस्य विद्यां धारयतो भवेत् राजदस्योग्रहादिभ्यो व्याध्यादिभ्यश्च कहिर्चित् इमां विद्यां पुरा कश्चित् कौशिको धारयन् द्विजः योगधारणया स्वाङ्गं जहौषा मरुधन्वनी तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्ररथस्त्रीभिर्वृतो यत्र दुजक्षयः गगनान्यपतत् सद्यः स विमानो ह्यवाक्शिराः स बालखिल्यवचना दस्थिन्यादाय विस्मितः प्रास्य प्राची सरस्वत्यां स्नात्वा धाम स्वमन्वगात् य इदं शृणुयात् काले यो धारयति चादृतः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् श्रीशुक उवाच एतां विद्यामधिगतो विश्वरूपाच्छक्रतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृगेसुरान्। श्रीमद्भागवते महापुराणे षष्ठस्कन्धे अष्टमेऽध्याये नारायणवर्मस्तोत्रं सम्पूर्णम्। श्रीगणेशाय नमः। राजोवाच यया गुप्तः सहस्राक्षः सवाहान् रिपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रिलोक्या बुभुजे श्रियं भगवंस्तन्ममाख्याहि वर्मनारायणात्मकं यथा ततायिनः शत्रून् येन गुप्तो जयन्मृधे। श्रीशुक उवाच मृतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छते नारायणाख्यं वरमाह तदिहैकमनाः शृणु। श्रीविश्वरूप उवाच धौताङ्घ्रिपाणिराचम्य सपवित्र उदङ्मुखः कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः नारायणमयं वर्म सन्नहेद्भय आगते दैवभूतात्मकर्मभ्यो नारायणमयः पुमान् पादयोर्जानुनोरुर्वो रुदरे हृद्यथोरसि मुखे शिरस्यानुपूर्व्या दोङ्कारादीनि विन्यसेत्। ॐ नमो नारायणायेति विपर्ययमथापि वा करन्यासं ततः कुर्यात् द्वादशाक्षरविद्यया प्रणवादियकारान्त मङ्गुल्यङ्गुष्ठपर्वसु न्यसेद्धृदय ओङ्कारं विकारमनुमूर्धनि सकारं तु भ्रुवोर्मध्ये णकारं शिखया न्यसेत् वेकारं नेत्रयोर्युञ्जान् नकारं सर्वसन्धिषु मकारमस्त्रुमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः सर्विसर्गं फणन्तं तत् सर्वदिक्षु विनिर्दिशेत्। ॐ विष्णवे नमः इत्यात्मानं परं ध्येयेत् ध्येयं षट्शक्तिभिर्युतं विद्यातेजस्तपोमूर्तिमिमं मन्त्रमुदाहरेत्। ॐ हरिर्विदध्यान् मम सर्वरक्षां न्यस्ताङ्घ्रिपद्मः पदगेन्द्रपृष्ठे धरारिचर्मासि गदेषु चाप पाशान् दधानोऽष्टगुणोऽष्टबाहुः जलेषु मां रक्षतु मत्स्यमूर्तिर्यादो गणेभ्यो वरुणस्य पाशात् स्थलेषु माया भटुवामनोऽव्यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गे स्वटव्याजिमुखादिषु प्रभुः पाया नृसिंहोऽसुरयूथपारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनिर्दुन्यपतश्च गर्भाः
रक्षत्वसौ माध्वनियज्ञकल्पः स्वदष्टयोनीतधरो वराहः रामोद्रिकूटेष्वथ विप्रवासे सलक्ष्मणो व्याध्वर्ताग्रजो मामुग्रधर्मादखिलात् प्रमादान् नारायणः पातु नरश्च हासात् दत्तस्त्वयोगादथ योगनाथः पायाद्गुणेशः कपिलः कर्मबन्धात् सनत्कुमारो वतु कामदेवा द्वयग्रीवो मां पथि देवहेलनात् देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मां निरयादशेषात् धनवन्तरिर्भगवान् पात्वपथ्यात् द्वन्द्वाद्भयाद्रिषभो निर्जितात्मा यज्ञश्च लोकादवताज्जनान्ताद् बलो गणात् क्रोधवसादहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाषण्डगणात् प्रमादात् कल्किः कलेहकालमलात् प्रपातु धर्मावनायोरुग्रितावतारः मां केशवो गदया प्रातरव्यात् गोविन्द आशङ्गव आत्तवेणुः नारायणः प्राह्न उदात्तशक्तिर्मध्यन्दिने विष्णुररीन्द्रपाणिः देवोपराह्ने मधुहोग्रधन्वा सायन्त्रिधामावतु माधवो मां दोषे हृषीकेश उतार्धरात्रे निशीथ एको वतु पद्मनाभः श्रीवत्सधामा पररात्र ईशः प्रत्यूष ईशोऽसिधरो जनार्दनः दामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तानलतिग्मनेमि भ्रमत्समन्ताद्भगवत्प्रयुक्तं दन्दग्धिदन्दग्ध्यरिसैन्यमासु कक्षं यथा वातसखो हुतासः गदेशनिस्पर्शनविस्फुलिङ्गे निस्पिन्ध्यजितप्रियासि कूष्माण्डवैनायकयक्षरक्षो भूतग्रहाश्चूर्णयचूर्णयारीन् त्वं यातु धानप्रमथप्रेतमात्री पिशाचविप्रग्रहघोरद्रष्टीन् नरेन्द्रविद्रावय कृष्णपूरितो भीमस्वनोरेर्हृदयानि कम्पयन् त्वं तिग्मधारासि वरारिसैन्य मीशप्रयुक्तो मम छिन्धि छिन्धि चक्षुंसि चर्मन् शतचन्द्रछादय द्विषामघानां हरपापचक्षुषां यन्नो भयं गृहेभ्योऽभूत् केतुभ्यो नृभ्य एव च सरीसृपेभ्यो दंष्ट्रिभ्यः भूतेभ्यो घेभ्य एव च शर्माण्डेतानि भगवन्नाम रूपास्त्रकीर्तनात् प्रयान्तु संशयं सद्यो येन्ये श्रेयः प्रतीपकाः गरुणो भगवांस्तोत्रस्तोमश्छन्दोमयः प्रभुः रक्षत्वशेषकृच्छ्रेभ्यो विश्वक्षेणः स्वनामभिः सर्वापद्यो हरिर्नाम रूपयानायुधानिनः बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः यथा हि भगवानेव वस्तुतः सदसच्चयत् सत्येनानेन नः सर्वे यान्तु नाशमुपद्रवाः यथैकाज्ञानुभावानां विकल्परहितः स्वयं भूषणायुधलिङ्गाख्या दत्ते शक्तिः स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः विदिक्षुदिक्षूर्ध्वमदः समन्ता दन्तर्बहिर्भगवान्नारसिंहः प्रहापयन् लोकभयं स्वनेन स्वतेजसा ग्रस्तसमस्ततेजाः मघवन्निदमाख्यातं वर्मनारायणात्मकं विजेष्यञ्जसा येन दंसितोऽसुरयूथपान् एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा पदा वा संस्पृशेत् सद्यः साध्वसात् स विमुच्यते न कुतश्चिद्भयं तस्य विद्यां धारयतो भवेत् राजदस्योग्रहादिभ्यो
व्याध्यादिभ्यश्च कहिर्चित् इमां विद्यां पुरा कश्चित् कौशिको धारयन् द्विजः योगधारणया स्वाङ्गं जहौषा मरुधन्वनी तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्ररथस्त्रीभिर्वृतो यत्र दुजक्षयः गगनान्यपतत् सद्यः स विमानो ह्यवाक्शिराः स बालखिल्यवचना दस्थिन्यादाय विस्मितः प्रास्य प्राची सरस्वत्यां स्नात्वा धाम स्वमन्वगात् य इदं शृणुयात् काले यो धारयति चादृतः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात्। श्रीशुक उवाच एतां विद्यामधिगतो विश्वरूपाच्छक्रतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृगेसुरान्। श्रीमद्भागवते महापुराणे षष्ठस्कन्धे अष्टमेऽध्याये नारायणवर्मस्तोत्रं सम्पूर्णम्। श्रीगणेशाय नमः। राजोवाच यया गुप्तः सहस्राक्षः सवाहान् रिपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रिलोक्या बुभुजे श्रियं भगवंस्तन्ममाख्याहि वर्मनारायणात्मकं यथा ततायिनः शत्रून् येन गुप्तो जयन्मृधे। श्रीशुक उवाच मृतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छते नारायणाख्यं वरमाह तदिहैकमनाः शृणु। श्रीविश्वरूप उवाच धौताङ्घ्रिपाणिराचम्य सपवित्र उदङ्मुखः कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः नारायणमयं वर्म सन्नहेद्भय आगते दैवभूतात्मकर्मभ्यो नारायणमयः पुमान् पादयोर्जानुनोरुर्वो रुदरे हृद्यथोरसि मुखे शिरस्यानुपूर्व्या दोङ्कारादीनि विन्यसेत्। ॐ नमो नारायणायेति विपर्ययमथापि वा करन्यासं ततः कुर्याद् द्वादशाक्षरविद्यया प्रणवादियकारान्त मङ्गुल्यङ्गुष्ठपर्वसु न्यसेद्धृदय ओङ्कारं विकारमनुमूर्धनि सकारं तु भ्रुवोर्मध्ये णकारं शिखया न्यसेत् वेकारं नेत्रयोर्युञ्जान् नकारं सर्वसन्धिषु मकारमस्त्रुमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः सर्विसर्गं फणन्तं तत् सर्वदिक्षु विनिर्दिशेत्। ॐ विष्णवे नमः इत्यात्मानं परं ध्येयेत् ध्येयं षट्शक्तिभिर्युतं विद्यातेजस्तपोमूर्तिमिमं मन्त्रमुदाहरेत्। ॐ हरिर्विदध्यान् मम सर्वरक्षां न्यस्ताङ्घ्रिपद्मः पदगेन्द्रपृष्ठे धरारिचर्मासि गदेषु चाप पाशान् दधानोऽष्टगुणोऽष्टबाहुः जलेषु मां रक्षतु मत्स्यमूर्तिर्यादो गणेभ्यो वरुणस्य पाशात् स्थलेषु माया भटुवामनोऽव्यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गे स्वटव्याजिमुखादिषु प्रभुः पाया नृसिंहोऽसुरयूथपारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनिर्दुन्यपतश्च गर्भाः रक्षत्वसौ माध्वनियज्ञकल्पः स्वदष्टयोनीतधरो वराहः रामोद्रिकूटे स्वथ विप्रवासे स लक्ष्मणो व्याध्वर्ताग्रजो मामुग्रधर्मादखिलात् प्रमादान् नारायणः पातु नरश्च हासात् दत्तस्त्वयोगादथ योगनाथः पायाद्गुणेशः कपिलः कर्मबन्धात् सनत्कुमारो वतु कामदेवा द्वयग्रीवो मां पथि देवहेलनात्
देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मां निरयादशेषात् धनवन्तरिर्भगवान् पात्वपथ्यात् द्वन्द्वाद्भयाद्रिषभो निर्जितात्मा यज्ञश्च लोकादवताज्जनान्ताद् बलो गणात् क्रोधवसादहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाषण्डगणात् प्रमादात् कल्किः कलेहकालमलात् प्रपातु धर्मावनायोरुग्रितावतारः मां केशवो गदया प्रातरव्यात् गोविन्द आशङ्गव आत्तवेणुः नारायणः प्राह्न उदात्तशक्तिर्मध्यन्दिने विष्णुररीन्द्रपाणिः देवोपराह्ने मधुहोग्रधन्वा सायन्त्रिधामावतु माधवो मां दोषे हृषीकेश उतार्धरात्रे निशीथ एकोऽवतु पद्मनाभः श्रीवत्सधामा पररात्र ईशः प्रत्यूष ईशोऽसिधरो जनार्दनः दामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तानलतिग्मनेमि भ्रमत्समन्ताद्भगवत्प्रयुक्तं दन्दग्धिदन्दग्ध्यरिसैन्यमासु कक्षं यथा वातसखो हुतासः गदे सनिस्पर्शनविस्फुलिङ्गे निस्पिन्ध्यजितप्रियासि कूष्माण्डवैनायकयक्षरक्षो भूतग्रहाश्चूर्णय चूर्णयारीन् त्वं यातु धानप्रमथः प्रेतमात्री पिशाच विप्रग्रहघोरदृष्टीन् नरेन्द्रविद्रावय कृष्णपूरितो भीमस्वनोरेर्हृदयानि कम्पयन् त्वं तिग्मधारासि वरारिसैन्य मीशप्रयुक्तो मम छिन्धि छिन्धि चक्षुंसि चर्मन् शतचन्द्रछादय द्विषामघानां हरपापचक्षुषां यन्नो भयं ग्रहेभ्यो भूत् केतुभ्यो नृभ्य एव च सरीसृपेभ्यो दंष्ट्रिभ्य भूतेभ्यो घेभ्य एव च सर्वाण्येतानि भगवन्नाम रूपास्त्रकीर्तनात् प्रयान्तु संशयं सद्यो येन्ये श्रेयः प्रतीपकाः गरुणो भगवांस्तोत्रस्तोमश्छन्दोमयः प्रभुः रक्षत्वशेषकृच्छ्रेभ्यो विश्वक्षेणः स्वनामभिः सर्वापद्यो हरिर्नाम रूपयानायुधानिनः बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः यथा हि भगवानेव वस्तुतः सदसच्चयत् सत्येनानेन नः सर्वे यान्तु नाशमुपद्रवाः यथैकाज्ञानुभावानां विकल्परहितः स्वयं भूषणायुधलिङ्गाख्या दत्ते शक्तिः स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः विदिक्षुदिक्षूर्ध्वमदः समन्ता दन्तर्बहिर्भगवान्नारसिंहः प्रहापयन् लोकभयं स्वनेन स्वतेजसा ग्रस्तसमस्ततेजाः मघवन्निदमाख्यातं वर्मनारायणात्मकं विजेष्यञ्जसा येन दंसितोऽसुरयूथपान् एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा पदा वा संस्पृशेत् सद्यः साध्वसात् स विमुच्यते न कुतश्चिद्भयं तस्य विद्यां धारयतो भवेत् राजदस्योग्रहादिभ्यो व्याध्यादिभ्यश्च कहिर्चित् इमां विद्यां पुरा कश्चित् कौशिको धारयन् द्विजः योगधारणया स्वाङ्गं जहौषा मरुधन्वनी तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्ररथस्त्रीभिर्वृतो यत्र दुजक्षयः गगनान्यपतत् सद्यः स विमानो ह्यवाक्शिराः स बालखिल्यवचना दस्थिन्यादाय विस्मितः प्राच्य प्राची सरस्वत्यां
स्नात्वा धाम स्वमन्वगात् य इदं शृणुयात् काले यो धारयति चादृतः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात्। श्रीशुक उवाच एतां विद्यामधिगतो विश्वरूपाच्छक्रतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृगेसुरान्। श्रीमद्भागवते महापुराणे षष्ठस्कन्धे अष्टमेऽध्याये नारायणवर्मस्तोत्रम संपूर्णम्। इसी प्रकार के वीडियो देखने के लिए चैनल को भी सब्सक्राइब करें, वीडियो शेयर करें, लाइक करें। मिलते हैं एक और वीडियो में। जय श्री राम।